जयतु अञ्जनीपुत्रधीवरज्ञानरत्नसुधाकरा जय त्रिलोकविकासभासुरचारुरूपकपीश्वरा जय महाभजरङ्गिविक्रम सद्गुणाकरशेकरा पवनसु न धीरा शक्तिहस्तसुकेतना धीरकाञ्चन वज्रसन्निभदे हराक्षसभञ्जना भूरि दुर्गुणनाश सरिनन्दना, मारुति हनुमन्तराघवभक्तमा रविकुलोत्तमकार्यचातुररामदूतमहोन्नता शिवतनुद्भव दिव्यविग्रहसिद्धयोगजगन्नुता विविधसहस्त्रबुधेन्द्र वन्दिता पवनसुता परमसूक्ष्ममहातिरूपकभक्तवत्सलपावनि निरति मानस नित्यसन्तसकारणा धरणि जानि मनोव्यथा हरतानवान्तकथिमनिवनसुता यमकुबेरदिगीसवन्दितात्मनिग्रहपूजिता समरवीरय हि सनारदिसुरस्तुता अमरवन्दितपादपङ्कजष्टसिद्धिविभूषिता पवनसुतः रामरसायनामृतसारसेवित तन्मया वरदलक्ष्मणप्राणरक्षकवा नरोत्तमचिन्मया धरविभीषणराजका सकलभूतपि सा च संहर सर्वरोगनिवारण प्रकटसङ्कटनाशङ्करभास्कराजयकारणाकटरूपसमुद्रलङ्घन विश्वरूपमहागुणा पवनसुतः सतततारकमन्त्रनायक सर्वलोककृपाकरा पतितपावनमोक्षदायकवं सवर्धनश्रीकरा अतुल मानसशान्तिदायक आत्मसंस्थित ईश्वरा पवनसुत जयतु अञ्जनीपुत्रधीवरज्ञानरत्नसुधाकरा जय त्रिलोकविकासभासुरचारुरूपकपीश्वरा